नमस्कारः मित्राणि। अद्य वयं पर्यायपदानां विषये किञ्चित् ज्ञास्यामः। संस्कृतभाषायां नानाविधाः शब्दाः सन्ति। यथा यथा भाषाविकासः भवति तथा तथा एकस्मिन् एव अर्थे बहवः शब्दाः प्रयुक्ताः भवन्ति। एवम् एकस्मिन् एव अर्थे उपयुज्यमानाः बहवः शब्दाः पर्यायशब्दाः इति कथ्यन्ते। समानार्थकशब्दाः इत्यपि वदन्ति। उदाहरणार्थं रविः, भानुः, पूषा, अंशुमाली, भास्करः इत्यादयः सूर्यः इत्यर्थे पर्यायशब्दाः। भूमिः इत्यर्थे क्षितिः, वसुधा, वसुन्धरा, अवनिः, काश्यपी, मेदिनी, मही इत्यादयः पर्यायशब्दाः। यद्यपि पर्यायपदानि प्रायः समानलिङ्गकानि भवन्ति तथापि केचन भिन्नलिङ्गकाः स्युः। उदाहरणार्थं पत्नी इति स्त्रीलिङ्गपदस्य पर्यायपदे कलत्रं नपुंसकलिङ्गे, दाराः पुल्लिङ्गे स्तः। अन्य केचन शब्दाः समानरूपाः अपि भिन्नलिङ्गकत्वेन भिन्नार्थकाः, भिन्नपर्यायिनः च भवन्ति। उदाहरणार्थं मित्रः इति पुल्लिङ्गपदस्य पर्यायपदानि सूर्यः, रविः, भानुः, भास्करः इत्यादयः। परन्तु मित्रम् इति नपुंसकलिङ्गपदस्य पर्यायपदानि वयस्यः, स्नेहितः, सुहृत् इत्यादयः। अग्रे इतोपि पर्यायपदानां विषये ज्ञास्यामः। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।